त्या कुरुकुरु स्वाहा ॐ नमो भगवते वर्णाकर्शना भैरवाय धनधान्य वृद्धिकराय शीघ्रं धनं धान्यम् स्वर्णं देहि देहि दस्यवत्या कुरुकुरु स्वाहा

य क्षीत्रक्षीत्रं धनमान्यं धान्यं व्यवस्या स्वाहा भैरवलयते

नमो भगवते हि वनाकर्षणाय भैरवाय धनदान्यान्दरायणो क्षेत्रं सुन्यं धनवर्णं देहि स्वाहा देहि कुरो देहितेमो भगवते

धान्यम स्वर्णम देहि देहि वस्य वस्य कुरु स्वाहा ओम नमो भगवते स्वर्णाकर्षण भैरवाय धनधान्य वृद्धिकराय शीघ्र धन धान्यम स्वर्ण देहि देहि वस्य वस्य गुरु उर गुरु स्वाहा ओम नमो भगवते स्वर्णकारशना भैरवाय धनधान्या वृद्धिकराया शीघ्रं धनं दान्यं स्वर्णं देहि देहि भैरवाय धनधान्य वृद्धिकराय शीघ्रं धनं धान्यं स्वर्णं देहि देहि वस्य वस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णाकर्षणा भैरवाय धनधान्या वृद्धिकराय शीघ्रं धनं दान्यं स्वर्णं देहि देहि वस्यवस्य कुरु कुरु स्वाहा ॐ नमो भगवते स्वर्णाकर्षणा भैरवाय धनधान्या वृद्धिकराय शीघ्रं धनं दान्यं स्वर्णं